ॐ श्री परमात्मने नमः। श्री विष्णु सहस्रनाम स्तोत्रम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासां ततो जयमुदीरयेत्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्या पारिसत्या परः सतम् विघ्नं निघ्नन्ति सततं विषक्षेणं तमाश्रये। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषम् पराशरात्मजं वन्दे शुकतातं तपोनिधिम्। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रविष्णवे। श्री वैशम्पायन उवाच। श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभासत। युधिष्ठिरुवाच। किमेकं दैवतं लोके किं वापेकं परायणम् स्तुवन्ता कं कमर्चन्तः प्राप्नुर्मानवाः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच। जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। त्वमेव चारयन् नित्यं भक्ता पुरुषमव्ययम् ध्यायन् स्तुवन्नमय्यश्च यजमानस्तमेव च। अनादिनिधनं विष्णु सर्वलोकमहेश्वरम् लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम् लोकनाथं महद्भूतं सर्वभूतभोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवे चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं दैवतानां च भूतानां यो व्यः पिता। यथा सर्वाणि भूतानि भवन्त्याद्युगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णो नाम सहस्रं मे शृणुपापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परगीतानि तानि वक्ष्यामि भूतये। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगविद्यानगम्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथम्। विष्णुं विष्णु वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः। नारसिंह बभू श्रीमान् केशवा पुरुषोत्तमः सर्वा सर्वा शिवस्थानो भूतानिधिर्व्ययः। शम्भो भावनो भर्ता प्रभुरः प्रभुरीश्वरः स्वयम्भू शम्भुरादित्या कुशलाक्षो महाश्वनः। अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभो मरप्रभुः। विश्वकर्मा मनुस्त्वष्टास्तविष्टास्तविरो ध्रुवः अग्राह्या श्वासिता कृष्णो लोहिताक्षा प्रदर्दनः। प्रभूतस्त्रिकुग्धामा पवित्रं मङ्गलं परम्। ईशाना प्राणदा प्राणो ज्येष्ठा श्रेष्ठा प्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः। अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान्। श्रीसः शरणं सर्वा विश्वनेता प्रजा भवः। अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरुच्युतः। वृषा कपिरमेयात्मा सर्वयोगविनिःसृतः। वसुर्वसु मनः सत्यः समात्मा समितः समः। अमोघः पुण्डरीकाक्षो विश्वकर्मा विशाकृतिः। रुद्रो बहुशिरा बहुभिर्विश्वयोनि शुचिस्रवा। अमृतः श्वासदास्ताणोर्वरारोहो महातपः। स्वर्गः सर्वविद्भानो भिक्षसेनो जनार्दनः। वेदो वेद्यद्गङ्गो वेदाङ्गो वेदवित्कविः। लोकाध्यक्षासुराध्यक्षो धर्माध्यक्षा कृताकृतः। चतुरात्मा चतुर्व्यूः चतुर्दिष्टा चतुर्भुजः। भाजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः। अनघो विजयो जेता विश्वयोनिः पुनर्वसुः। उपेन्द्रो वामनः प्रांशुरमोघः शुचिरुर्जितः। अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः। वेद्यो वैद्यः सदा योगी वीरः माधो मधुः। अतीन्द्रियो महामाहो महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिद्रेश वपुः श्रीमान् मेयात्मा महादृढ्। महीश्वासो महीभर्ता श्रीनिवासः सतां गतिः। अनिरुद्धः सुरानन्दो गोविन्दो गोविदां पतिः। मरीचिर्दमनो हंसः सुवर्णो भुजगोत्तमः। हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः। अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमा स्थिरः। अजो दुर्स्मर्शनः शास्ता विशुद्धात्मा सुरारिः। गुरुर्गुरुत्तमो धामा सत्यः सत्यपराक्रमः। निमिषो निमिषः सद्विश्वासस्पतिरुदारधि। अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः। सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्। आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः। अह संवर्तको वह्निर्नर्णो धरणीधरः। सुप्रसादा प्रसन्नात्मा विश्वधिक् विश्वभुग्विभुः। सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः। असङ्ख्येयो प्रमेयात्मा विशिष्टा सेजकृच्छुषिः। सिद्धार्था सिद्धसङ्कल्पा सिद्धिदा सिद्धिसाधनः। वृषा हि वृषभो विष्णुर्विश्वपर्वा विशोदरः। वर्धनो वर्धमानशा विविक्ता श्रुतिसागरः। शुभजो दुर्धरो वाग्मी महेन्द्रो वशदो वशुः। नैकरूपा बृहद्रूपा शिविष्टा प्रकाशनः। ओजस्तेजोधिधरः प्रकाशात्मा प्रतापनः। हृद्यः स्पष्टाक्षरो मन्त्रश्चन्द्राद्भास्कराद्युतिः। अमृतासुद्भो भानो शशिबिन्दो सुरेश्वरः। औषधं जगदः सेतु सत्यधर्मपराक्रमः। भूतभव्यभवन्नाथः पवनः पावनो नलः। कामः कामकृत्कान्ता कामः कामप्रदः प्रभुः। युगादिकृद्युगावर्तो नैकमायो महासनः। अदृश्यो व्यक्तरूपश्च सहस्रचिन्तनन्तजित्। इष्टो विशिष्टा शिष्टेष्टा शिखण्डी नहिषो वृषः। क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः। अच्युतः प्रथितः प्राणा प्राणदो वासुवानुजः। अपां निधिर्दृष्टात्मा प्रमत्तः प्रतिष्ठितः। स्कन्दः स्कन्दरो धूर्यो वरदो वायुवाहना। वासुदेवो बृहद्भानु राधदेवो पुरन्दरः। अशोकस्तारणस्तारा शूरः सौरिजनेश्वरः। अनुकूला सदावर्ता पद्मी पद्मिनिभीक्षणः। पद्मनाभो रविन्दाक्षा पद्मगर्भा सलिलभृत्। महर्षिरिद्धो वृद्धात्मा महोक्षो गरुडध्वजः। अतुलः सरवो भीमः संयज्ञो हविर्हरिः। सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः। विक्षरो रोहितर्मार्गो हेतुर्दामोदरः सः। महीधरो महाभागो वेगवान्मितासनः। उद्भवासो भणादेवः श्रीगर्भः परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनो गुहा। व्यवस्यायो व्यवस्थाना स्थानदा स्थानदो ध्रुवः। परद्धि परमस्पष्टा तुष्टा पुष्टा सुवेक्षणः। रामो विरामो विर्गो मार्गो नेयो नयो नयः। वीरः शक्तिमदां श्रेष्ठो धर्मो धर्मिदुत्तमः। वैकुण्ठा पुरुषा प्राणा प्राणदः प्रणवा पृथुः। हिरण्यगर्भः सत्नुघ्नो वाप्तो वायुरथोक्षजः। ऋतु सुदर्शनः कालः परमेष्टि परिग्रहः। उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तारस्तावरस्तारो प्रमाणं बीजमव्ययम्। अर्थो नर्थो महाकोशो महाभोगो महाधनः। अनिवृष्णः साविष्टो भूधर्वैपो महानखः। नक्षत्रनेमिर्नक्षत्री शमी सामा शमीहनः। यज्ञ यज्ञो महीजस्य क्रतुः सत्रं सतां गतिः। सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम्। सुव्रतः सुमुखः सूक्ष्मः सुघोषो सुखदा सुरहित्। मनोहरो क्रोधो वीरबाहुर्विदारणः। स्वापना स्वापसो वापि नैकात्मा नैककर्मकृत्। वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः। धर्मगुप्धर्मके धर्मे सद सद सदमक्षराम्। अविज्ञाता सहस्रान्तर्भृदाता कृतनिक्षणः। कवस्तविनेनि स्वस्थस्था सिंहो भूतमहेश्वरः। आदिदेवो महादेवो देवेशो देवभिद्गुरुः। उत्तरो गोपतिर्गोप्ता ज्ञानगम्या पुरातनः। शरीरभूद्भृद्भोक्ता कवीन्द्रो भूरिदक्षिणः। सोमपामृतपः सोमा पुरजित्पुरुषोत्तमः। विनियोजयः सत्यसन्धो दासार्हः शाश्वतां पतिः। जीवो विनियता साक्षी मुकुन्दो मितिविक्रमः। अम्भो निन्धिरनन्तात्मा मधो दधीशयोन्दकः। अजो महाजा स्वाभाव्यो जितामित्रः प्रमोदनः। आनन्दो नन्दनो नन्दः सतधर्मा त्रिविक्रमा। महर्षि कपिलाचार्य कृतज्ञो मेतनीपतिः। त्रिपदस्त्रिदशादक्षो महाशृङ्गाकृतान् कृत्। महावराहो गोविन्दा सुषेणः कर्णाङ्गतिः। गुह्यो गभीरो गहनो गुप्तचक्रगदाधरः। वेद्या साङ्गोजितः कृष्णो दृढा सङ्कर्षणोच्युतः। वरुणो वारुणो वृक्षः वृषलाक्षो महामनः। भगवान् भगहानन्दे वनमाली हलायुधः। आदित्यो ज्योतिरादित्या सहितृणगतिसत्तमः। सुन्धवाखण्डपरशुर्दारुणो दरुणप्रदः। दिवस्पृक्सर्विद्यासो वासस्पतिरयो निजः। त्रिसामासामगः सामा निर्वाणं भेषजां भिषाक्। सन्न्यासिपृच्छ महाशान्तो निष्ठा शान्तिः परायणम्। शुभाङ्गा शान्तिदा षष्ठा कुमुदः कुवलेशयः। गोहितिर्गोपतिर्गोप्ता वृषभाक्षो विषप्रियः। अनिवर्ति निवृत्तात्मा संचेता क्षेणकिच्छिवः। श्रीवत्सवक्षा श्रीवासा श्रीपतिः श्रीमताम्बरः। श्रीधा श्रीसः श्रीनिवासा श्रीनिधि श्रीविभावनः। श्रीधरा श्रीकरः श्रेयः श्रीमालोकस्त्रयाश्रयः। स्वच्छः स्वङ्गः सुदानन्दो नन्दिर्ज्योतिर्गणेश्वरः। विजेतात्मा विधेतायात्मा सद्कीर्तिच्छिन्न संशयः। उदीर्णः सर्वतत्तक्षुर्गणेशा श्वासतस्थिरः। भूषयो भूषणो भूतिर्विशोको शोकनाशनः। अर्चीनामार्चितः कुम्भा विशुद्धात्मा विशोधनः। अनिरुद्धो प्रतिरतः प्रद्युम्नो मितिविक्रमः। कालनेमि निहावीरः सौरी शूरजनेश्वरः। त्रिलोकात्मा त्रिलोकेशा केशवा केशिया हरिः। कामदेवा कामपाला कामी कान्ता कृतागमः। अनिद्रेशवपुर्विष्टो वीरोऽनन्तो धनञ्जयः। ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्म विवर्धनः। ब्रह्मविद् ब्राह्मणो ब्रह्मे ब्रह्मज्ञो ब्राह्मणप्रियः। महाकर्मो महाकर्मा महातेजा महोरगः। महाकर्तुर्महायज्ञा महायज्ञो महाहविः। स्तवः स्तवप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः। पूर्णः पूर्यता पुण्यः पुण्यकृतिरनामयः। मनोजवस्तीर्थकरो वसुरेता वसुप्रदः। वसुप्रदो वासुदेवो वसुर्वसुमना हविः। सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः। सूरसेनो यदुश्रेष्ठा सन्निवासा सुयामुनः। भूतावासो वासुदेवः सर्वासु नीलयो नलः। दर्भः दर्भदो दृप्तो धृद्रोथापराजितः। विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान्। अनेकमूर्तिरप्यग्धा सद्मूर्तिः सताननः। एको नैकः स्तवः कः किं यत्त्वत्परमोत्तमम्। लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः। सुवर्णवर्णो हेमाङ्गो वर्णाञ्चनाङ्गली। विरहा विषमाशून्यो धृता शीर्षलश्चलः। अमानदे मानदो मान्यो लोकस्वामी त्रिलोकधृ। सुमेधा मेधो धन्या सप्तमेधाधराधरः। त्रेजो वृषो धुतिधरः सर्वशस्त्रभिताम्बरः। व्यग्रहो न्यग्रहो व्यग्रो नैकसङ्गो गजाग्रजः। चतुर्मूर्तिर्चतुर्बाहु चतुर्व्यूः चतुर्गतिः। चतुरात्मा चतुर्भावश्चतुर्वेदवेदपात्। समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः। दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः। शुभाङ्गो लोकसारङ्गः सुन्दर्तुस्तवन्तुवर्धनः। इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भवः सुन्दरा सुन्दो रत्नाभा सुलोचनः। अर्घो वासनाशृङ्गे जयन्ती सर्वविजयी। सुवर्णबिन्दुरक्षोभ्यः सर्वागीश्वरेश्वरः। महाहृतो महाकर्तो महाभूतो महानिधिः। गुमदः कुन्दरः कुन्दः प्रजन्यः पावनो निलः। अमित्रासो मृतवपुः सर्वज्ञो सर्वतो मुखः। सुलभः सुव्रतः सिद्धः शत्रुषि शत्रुतापनः। न्यग्रोधोदुम्बरोधस्तारुणानिसूदनः। सप्तार्थे सप्तजिह्वा सप्तता सप्तवाहना। अमोतिरनघोचिन्तो भयकृत भयनाशनः। अणुबृहत्कृतस्थूलो गुणनिधिर्निगणो महान्। अधृता स्वधृता स्वांसः प्राङ्गवंशो वंशवर्धनः। भारबृहत्कथितो योगी योगीशः सर्वकामदः। आश्रमः श्रवणः सामः सुवर्णो वायुवाहना। धनुर्धरो धनुर्वेदो दण्डो डम्यतादमः। अपराजिता सर्वसहो नियन्ता नियमो यमः। सत्त्वान् सात्विकः सत्या सत्यधर्मपरायणः। अभिप्राय प्रियार्हुरः प्रियकृत् प्रीतिवर्धना। विहाय सद्गति ज्योति सुरुचिर्हुद्भुग्विभुः। रविर्विरोचना सूर्या सविता रविलोचनः। अनन्तो हुद्भुग्भोक्ता सुगतो नैकजोऽग्रजः। अनेविश्वासरामर्षि लोकधिष्ठानमद्भुतः। सनात् सनातनतमः कपिला कविरव्ययः। स्वस्तिदः स्वस्तिके स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः। अरुद्रः कुण्डली चक्रे विक्रमयुर्जित शासनः। सत्तातिगः सप्तसः शिशिरः सर्वरीकरः। अक्रूरा पेशलो दक्षो दक्षिणा समिताम्बरः। वितत्तमो वीतभयः पुण्यश्रवणकीर्तनः। उत्तारणो दुष्कृतः पुण्यो दुःस्वप्ननाशनः। वीरः रक्षणा सन्तो जीवना परिवस्थितः। अनन्तरोपोऽनन्तराश्रीजन्यमन्युभयापः। चतुरस्तो गभीरात्मा विदिशो व्यादिशो दिशः। अनादिभूर्भो लक्ष्मी सुवीरो रुचिराङ्गदः। जननो जन्म जन्मादिर्भीमो भीमपराक्रमः। आधार निलयो धाता पुष्पहासा प्रजागरः। ऊर्ध्व सत्फलाचार प्राणदा प्रणव प्रणः। प्रमाणं प्राणनिलया प्राणभित् प्राणजीवनः। तत्त्वं तद्विवेकात्मा जन्मितो जरातिकः। भूर्भुवस्तरुस्तारा सविता प्रपितामहः। यज्ञो यज्ञपति यज्ञ यज्ञाङ्ग्यो यज्ञवाहना। यज्ञभृत् यज्ञकृद्यज्ञे यज्ञभुग् यज्ञसाधनः। यज्ञाङ्गकृति यज्ञुह्य मन्मन्नाद एव च। आत्मयोनि स्वयं जातो व्यथा न सामगायनः। देवकी नन्दना षष्ठा सिद्धि सा पापनाशनः। संगबृन्दन्न की चक्रे सारंग धन्वा गदाधरः। रथांगपाणि रक्षोभ्य सरप्राहणायुधः। इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तिताम्। यैदं शृणुयान्नित्यं नित्या प्रकीर्तये नाशुभं प्राप्य किञ्चित् सोमुन्नेह च मानवः। वेदाङ्गो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत्। वैश्यो धन समृद्ध्या स्यात् शूद्रा सुखमवाप्नुयात्। धर्मार्थे प्राप्नुयात् धर्म अर्थार्थे चात्रमवाप्नुयात्। कामानाप्नुयात् कामे प्रजार्थे प्राप्नुयात् प्रजाम्। भक्तिमान्या सदुत्थाय शुचिस्तद्गतमानसः। सहस्रं वासुदेवस्य नाम्ना एतत् प्रकीर्तयेत्। यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च। अचलं श्रियमाप्नोति श्रेयः प्राप्तुमनुत्तमाम्। न भयं कचिदाप्नोति वीर्यं तेजस् विन्दते। भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः। रोगात्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात्। भयान्मुच्येत भीतस्थो मुच्येतापन्न आपदः। दुर्गारतिरत्याशु पुरुषा पुरुषोत्तमाम्। स्तुवन्नाम सहस्रेण नित्यं भक्तसमन्वितः। वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः। सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम्। न वासुदेव भक्तानां नाशुभं विद्यते क्वचित्। जनमित्रजराभ्यादि भयं नैवोपजायते। एवं स्तवम् अधीयाना श्रद्धा भक्तसमन्वितः। युज्येतात्मसुखशान्ति श्रीधृति स्मृतिकीर्तिभिः। न क्रोधो न मात्सर्यं न लोभो नाशुभा मतिः। भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे। द्यौः चन्द्रार्क नक्षत्राखं दिशो भूर्मधो दधिः। वासुदेवस्य वीर्येण विवृतानि महात्मनः। ससुरासुरगन्धर्वं शरजोक्षराक्षसं जगद्वशे वर्तेदं कृष्णस्य चराचरम्। इन्द्राणि मनो बुद्धिः सत्त्वं तेजो बलं धृतिः। वासुदेवात्मकन्याहु क्षेत्रं क्षेत्रज्ञ एव च। सर्वागमानमाचार प्रथमं परिकल्पते। आचार प्रभो धर्मो धर्मश्च प्रभुरच्युतः। ऋष्यः पितरो देवा महाभूतानि धातवः। जङ्गमं चेदा जगन्नारायणोद्भवा। योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च। वेदा शास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात्। एको विष्णु महद्भूतं पृथग्भूतानि केकशः। स्त्रीलोकान् व्याद्भूतात्मा भुङ्क्ते विश्वभुग्व्ययः। एवं स्तवन् भगवतो विष्णुव्यासेन कीर्तिताम्। पठेद्य इच्छेत् पुरुषा श्रेयः प्राप्तु सुखानि च। ईश्वरमजं देवं जगतः प्रभुमव्ययाम्। भजन्ति ये पुरुषराक्षां न ते यान्ति पराभवम्। न ते यान्ति पराभवम्। ॐ नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासां ततो जयमुदीरयेत्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्या पारिषद्या परः सतम्। विघ्नं निघ्नन्ति सततं विषक्षेणं तमाश्रये। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषम्। पराशरात्मजं वन्दे शुकतातं तपोनिधिम्। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे। नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने। सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रविष्णवे। श्री वैशम्पायन उवाच। श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः। युधिष्ठिरः सान्त्वनवं पुनरेवाभ्यभासत। युधिष्ठिरुवाच। किमेकं दैवतं लोके किं वापेकं परायणम्। स्तुवन्ता कं कमर्चन्तः प्राप्नुर्मानवाः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः। किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमम् स्तवन्नाम सहस्रेण पुरुषः सततोत्थितः। त्वमेव चारयन् नित्यं भक्ता पुरुषमव्ययम् ध्यायन् स्तवन्नमय्यश्च यजमानस्तमेव च। अनादिनिधनं विष्णु सर्वलोकमहेश्वरम् लोकाध्यक्षं स्तवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम् लोकनाथं महद्भूतं सर्वभूतभोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः। यद्भक्त्या पुण्डरीकाक्षं स्तवे चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं दैवतानां च भूतानां यो व्यः पिता। यथा सर्वाणि भूतानि भवन्त्याद्युगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णो नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परगीतानि तानि वक्ष्यामि भूतये। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगविद्यानगम्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथम्। विष्णुं विष्णु वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदां नेता प्रधानपुरुषेश्वरः। नारसिंह बभू श्रीमान् केशवा पुरुषोत्तमः। सर्वा सर्वा शिवस्थानो भूतानिधिर्व्ययः। शम्भो भावनो भर्ता प्रभुरः प्रभुरीश्वरः। स्वयम्भू शम्भुरादित्या कुशिराक्षो महाश्वनः। अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो हृषीकेशः पद्मनाभो मरप्रभुः। विश्वकर्मा मनुस्त्वष्टास्तविष्टास्तविरो ध्रुवः। अग्राह्या श्वासिता कृष्णो लोहिताक्षा प्रदर्दनः। प्रभूतस्त्रिकुब्धामा पवित्रं मङ्गलं परम्। ईशाना प्राणदा प्राणो ज्येष्ठा श्रेष्ठा प्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः। अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान्। श्रीसः शरणं सर्वा विश्वनेता प्रजा भवः। अह संवत्सरो व्यालः प्रत्यया सर्वदर्शनः। अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरुच्युतः। वृषा कबीरमेयात्मा सर्वयोगविनिःसृतः। वसुर्वसु मनः सत्य समात्मा समितः समः। अमोघा पुण्डरीकाक्षो विश्वकर्मा विशाकृतिः। रुद्रो बहुशिरा बहुविर्विश्वयोनि शुचिस्रवा। अमृतः स्वास्तास्ताणोर्वरारोहो महातपः। स्वर्गः सर्वविद्भानो भिक्षसेनो जनार्दनः। वेदो विद्यद्गङ्गो वेदाङ्गो वेदवित्कविः। लोकाध्यक्षासुराध्यक्षो धर्माध्यक्षा कृताकृतः। चतुरात्मा चतुर्व्यूः चतुर्दिष्टा चतुर्भुजः। भाजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः। अनघो विजयो जेता विश्वयोनिः पुनर्वसुः। उपेन्द्रो वामनः प्रांशुरमोघा शुचिरुर्जितः। अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः। वेद्यो वैद्यः सदा योगी वीरः माधो मधुः। अतीन्द्रियो महामाओ महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिद्रेश वपुः श्रीमान् मेयात्मा महादध्वे। महीश्वासो महीभर्ता श्रीनिवासः सतां गतिः। अनिरुद्धः सुरानन्दो गोविन्दो गोविदां पतिः। मरीचिर्दमनो हंसः सुवर्णो भुजगोत्तमः। हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः। अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमा स्थिरः। अजो दुर्स्मर्शनः शास्ता विशुद्धात्मा सुरारिहा। गुरुर्गुरुत्तमो धाम सत्य सत्यपराक्रमः। निमिषो निमिषः सद्विश्वासस्पतिरुदारधि। अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः। सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात्। आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः। अह संवर्तको वह्निर्नो धरणीधरः। सुप्रसादा प्रसन्नात्मा विश्वधिक् विश्वभुग्विभुः। सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः। असङ्ख्येयो प्रमेयात्मा विशिष्टा सिद्धिकृच्छुषिः। सिद्धार्था सिद्धसङ्कल्पा सिद्धिदा सिद्धिसाधनः। वृषाहि वृषभो विष्णुर्विश्वपर्वा विशोदरः। वर्धनो वर्धमानस्य विविक्ता श्रुतिसागरः। शुभजो दुर्धरो वाग्मी महेन्द्रो वशदो वशुः। नैकरूपा बृहद्रूपा शिविष्टा प्रकाशनः। ओजस्तेजोधिधरः प्रकाशात्मा प्रतापनः। हृद्यः स्पष्टाक्षरो मन्त्रश्चन्द्राद्भास्कराद्युतिः। अमृतासुद्भो भानो शशिबिन्दो सुरेश्वरः। औषधं जगदः सेतु सत्यधर्मपराक्रमः। भूतभव्यभवन्नाथः पवनः पावनो नलः। कामः कामभृत्कान्ता कामः कामप्रदः प्रभु। युगादिकृद्युगावर्तो नैकमायो महासनः। अदृश्यो व्यक्तरूपश्च सहस्रचिन्तनन्तजित्। इष्टो विशिष्टा शिष्टेष्टा शिखण्डी नहिषो वृषः। क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः। अच्युतः प्रथितः प्राणा प्राणदो वासुवानुजः। अपाम्निधिर्दृष्टात्मा प्रमत्तः प्रतिष्ठितः। स्कन्दः स्कन्दरो धूर्यो वरदो वायुवाहना। वासुदेवो बृहद्भानु राधदेवो पुरन्दरः। अशोकस्तारणस्तारा शूरः सौरिजनेश्वरः। अनुकूला सदावर्ता पद्मी पद्मिनिभीक्षणः। पद्मनाभो रविन्दाक्षा पद्मगर्भा सलीलभृत्। महर्षिरिद्धो वृद्धात्मा महोक्षो गरुडध्वजः। अतुलः सर्वो भीमः संयज्ञो हविर्हरिः। सर्वलक्षणलक्षण्यो लक्ष्मीवान् समतिञ्जयः। विक्षरो रोहितर्मार्गो हेतुर्दामोदरः सः। महीधरो महाभागो वेगवान्मितासनः। उद्भवा शोभणा देवः श्रीगर्भा परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनो गुहा। व्यवस्यायो व्यवस्थाना स्थानदा स्थानदो ध्रुवः। परद्धि परमस्पष्टा तुष्टा पुष्टा सुवीक्षणः। रामो विरामो विर्गो मार्गो नेयो नयो नयः। वीरः शक्तिमदां श्रेष्ठो धर्मो धर्मिदुत्तमः। वैकुण्ठा पुरुषा प्राणा प्राणदः प्रणवा पृथुः। हिरण्यगर्भः सत्नुघ्नो वाप्तो वायुरथोक्षजः। ऋतु सुदर्शनः कालः परमेष्टि परिग्रहः। उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तारस्तावरस्तारो प्रमाणं बीजमव्ययम्। अर्थो नर्थो महाकोशो महाभोगो महाधनः। अनिवृष्णः साविष्टो भूधर्वैपो महानखः। नक्षत्रनेमिर्नक्षत्री शमी श्यामा शमीहनः। यज्ञ यज्ञो महीजस्य क्रतुः सत्रं सतां गतिः। सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम्। सुव्रतः सुमुखः सूक्ष्मः सुघोषो सुखदा सुधीः। मनोहरोऽतिक्रोधो वीरबाहुर्विदारणः। स्वापना स्वापसो वापि नैकात्मा नैककर्मकृत्। वत्सलो वत्सलो वत्सी रत्नगर्भो धनेश्वरः। धर्मगुप्धर्मके धर्मे शद शद शदमक्षराम् अविज्ञाता सहस्रान्तर्भृदाता कृतनिक्षलः। कवस्त्रिनेमि स्वस्थस्था सिंहो भूतमहेश्वरः। आदिदेवो महादेवो देवेशो देवभिद्गुरुः। उत्तरो गोपतिर्गोप्ता ज्ञानगम्या पुरातनः। शरीरभूद्भृद्भोक्ता कवीन्द्रो भूरिदक्षिणः। सोमपामृतपः सोमा पुरजित् पुरुषोत्तमः। विनियोजयः सत्यसन्धो दासार्हः शाश्वतां पतिः। जीवो विनियता साक्षी मुकुन्दो मितिविक्रमः। अम्भो निन्धिरनन्तात्मा मधो दधीशयोऽन्तकः। अजो महाजा स्वाभाव्यो जितामित्रः प्रमोदनः। आनन्दो नन्दनो नन्दः सतधर्मा त्रिविक्रमा। महर्षि कपिलाचार्य कृतज्ञो मेतनीपतिः। त्रिपदस्त्रिदशादक्षो महाशृङ्गाकृतान् कृत्। महावराहो गोविन्दा सुषेणः करुणाङ्गतिः। गुह्यो गभीरो गहनो गुप्तचक्रगदाधरः। वेद्या स्वाङ्गोजितः कृष्णो दृढा सङ्कर्षणोच्युतः। वरुणो वारुणो वृक्षः वृषलाक्षो महामनः। भगवान् भगहानन्दे वनमाली हलायुधः। आदित्यो ज्योतिरादित्या सहितृणगतिसत्तमः। सुन्धवाखण्डपरशुर्दारुणो दरुणप्रदः। दिवस्पृक्सर्विद्यासो वासस्पतिरयो निजः। त्रिसामासामदः साम निर्वाणं भेषजां भिषाक्। सन्न्यासि महाशान्तो निष्ठा शान्तिः परायणम्। शुभाङ्गा शान्तिदा षष्ठा कुमुदः कुबलेशयः। गोहितिर्गोपतिर्गोप्ता विषवाक्षो विषप्रियः। अनिवर्ति निवृत्तात्मा संचेता क्षेणकिच्छिवः। श्रीवत्सवक्षा श्रीवासा श्रीपतिः श्रीमतां वरः। श्रीधा श्रीसः श्रीनिवासा श्रीनिधि श्रीविभावनः। श्रीधरा श्रीकरा श्रेया श्रीमालोकस्त्रयाश्रयः। स्वक्षः स्वङ्गः सदानन्दो नन्दिर्ज्योतिर्गणेश्वरः। विजेतात्मा विधेतायात्मा सद्कीर्तिचिह्न संशयः। उदीर्णः सर्वतत्तक्षुरनीशा श्वासतस्थिरः। भूषयो भूषणो भूतिर्विशोको शोकनाशनः। अर्चीनामार्चितः कुम्भा विशुद्धात्मा विशोधनः। अनिरुद्धो प्रतिरतः प्रद्युम्नो मितिविक्रमः। कालनेमि निहावीरः सौरी शूरजनेश्वरः। त्रिलोकात्मा त्रिलोकेशा केशवा केशिया हरिः। कामदेवा कामपाला कामी कान्ता कृतागमः। अनिद्रेशवपुर्विष्टो वीरो नन्तो धनञ्जयः। ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्म विवर्धनः। ब्रह्मविद्ब्राह्मणो ब्रह्मे ब्रह्मज्ञो ब्राह्मणप्रियः। महाकर्मो महाकर्मा महातेजा महोरगः। महाकर्तुर्महायज्ञा महायज्ञो महाहविः। स्तवः स्तवप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः। पूर्णः पूर्यता पुण्यः पुण्यकृतिरनामयः। मनोजवस्तीर्थकरो वसुरेता वसुप्रदः। वसुप्रदो वासुदेवो वसुर्वसुमनाहविः। सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः। सूरसेनो यदुश्रेष्ठा सन्निवासा सुयामुनः। भूतावासो वासुदेवः सर्वासु नीलयो नलः। दर्भः दर्भतो दृप्तो धृद्रोथा पराजितः। विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान्। अनेकमूर्तिरप्यग्धा सद्मूर्तिः सताननः। एको नैकः स्तवः कः किं यत्त्वत्परमोत्तमम्। लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः। सुवर्णवर्णो हेमाङ्गो वर्णाञ्चनाङ्गदी। विरहा विषमाशून्यो धृता शीर्षलश्चलः। अमानदे मानदो मान्यो लोकस्वामी त्रिलोकधृ। सुमेधा मेधो धन्या सप्तमेधाधराधरः। त्रेजो वृषो धुतिधरः सर्वशस्त्रभिताम्बरः। व्यग्रहो न्यग्रहो व्यग्रो नैकसङ्गो गजाग्रजः। चतुर्मूर्तिर्चतुर्बाहु चतुर्व्यूः चतुर्गतिः। चतुरात्मा चतुर्भावश्चतुर्वेदवेदपात्। समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः। दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः। शुभाङ्गो लोकसारङ्गा सुन्दर्तुस्तवन्तुवर्धनः। इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भवः सुन्दरा सुन्दो रत्नाभासुलोचनः। अर्घो वासनाशृङ्गे जयन्ती सर्वविजयी। सुवर्णबिन्दुरक्षोभ्यः सर्वागीश्वरेश्वरः। महाहृतो महागर्तो महाभूतो महानिधिः। कुमुदः कुन्दरः कुन्दः प्रजन्यः पावनो नीलः। अमित्रासो मृतवपुः सर्वज्ञो सर्वतो मुखः। सुलभः सुव्रतः सिद्धः शत्रुषि शत्रुतापनः। न्यग्रोधोदुम्बरोधस्सारुणानिसूदनः। सप्तार्थे सप्तजिह्वा सप्तता सप्तवाहना। अमोतिरनघोचिन्तो भयकृत भयनाशनः। अणुबृहत्कृतस्थूलो गुणनिधिर्निगणो महान्। अधृता स्वधृता स्वांसः प्राङ्गवंशो वंशवर्धनः। भारबृहत्कथितो योगी योगीशः सर्वकामदः। आश्रमः श्रवणः सामः सुवर्णो वायुवाहनः। धनुर्धरो धनुर्वेदो दण्डो डम्यतादमः। अपराजिता सर्वसहो नियन्ता नियमो यमः। सत्त्वान् सात्विकः सत्या सत्यधर्मपरायणः। अभिप्राय प्रियार्हुरः प्रियकृत् प्रीतिवर्धना। विहाय सद्गति ज्योति सुरुचिर्हुद्भुद्विभुः। रविर्विरोचना सूर्या सविता रविलोचनः। अनन्तो हुद्भुग्भोक्ता सुगतो नैतजोऽग्रजः। अनिर्विश्वासरामर्षि लोकधिष्ठानमद्भुतः। सनात् सनातनतमः कपिला कविरव्ययः। स्वस्तिदः स्वस्तिके स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः। अरुद्रः कुण्डली चक्रे विक्रमयुर्जित शासनः। सप्तातिगः सप्तसः शिशिरः सर्वरीकरः। अक्रूरा पेशलो दक्षो दक्षिणा समिताम्बरः। वितत्तमो वीतभयः पुण्यश्रवणकीर्तनः। उत्तारणो दुष्कृतः पुण्यो दुःस्वप्ननाशनः। वीरः रक्षणा सन्तो जीवना परिवस्थितः। अनन्तरूपो अनन्तराश्री जन्यमन्युभयापः। चतुरस्तो गभीरात्मा विदिशो व्यादिशो दिशः। अनादिभूर्भो लक्ष्मी सुवीरो रुचिराङ्गदः। जननो जन्म जन्मादिर्भीमो भीम पराक्रमः। आधार निलयो धाता पुष्पहासा प्रजागरः। ऊर्ध्व सत्फलाचार प्राणदा प्रणव प्रणः। प्रमाणं प्राणनिलया प्राणभित् प्राणजीवनः। तत्त्वं तद्विवेकात्मा जन्मितो जरातिकः। भूर्भुवस्तरुस्तारा सविता प्रपितामहः। यज्ञो यज्ञपति यज्ञ यज्ञाङ्ग्यो यज्ञवाहना। यज्ञभृत् यज्ञकृद् यज्ञे यज्ञभुग् यज्ञसाधनः। यज्ञाङ्गकृति यज्ञुह्य मन्मन्नाद एव च। आत्मयोनि स्वयं जातो व्यथा न सामगायनः। देवकी नन्दना षष्ठा सिद्धि सा पापनाशनः। सङ्गबृन्दन्नकी चक्री सारङ्गधन्वा गदाधरः। रथाङ्गपाणि रक्षोभ्य शरप्राहणायुधः। इतीदं कीर्तनीयस्य केशवस्य महात्मनः। नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तिताम्। यैदं शृणुयान्नित्यं निश्चा प्रकीर्तये। नाशुभं प्राप्य किञ्चित् सोमुन्नेह च मानवः। वेदाङ्गो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत्। वैश्यो धन समृद्ध्या स्यात् शूद्रः सुखमवाप्नुयात्। धर्मार्थे प्राप्नुयात् धर्म अर्थार्थे चात्रमवाप्नुयात्। कामानाप्नुयात् कामे प्रजार्थे प्राप्नुयात् प्रजाम्। भक्तिमान्या सदुत्थाय शुचिस्तद्गतमानसः। सहस्रं वासुदेवस्य नाम्ना एतत् प्रकीर्तयेत्। यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च। अचलं श्रियमाप्नोति श्रेयः प्राप्नुमनुत्तमाम्। न भयं कचिदाप्नोति वीर्यं तेजस्य विन्दते। भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः। रोगात्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात्। भयान्मुच्येत भीतस्थो मुच्येतापन्न आपदः। दुर्गायतिरत्याशु पुरुषा पुरुषोत्तमाम्। स्तुवन्नाम सहस्रेण नित्यं भक्तसमन्वितः। वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः। सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम्। न वासुदेव भक्तानां न शुभं विद्यते क्वचित्। जनमृत्युजराव्याधि भयं नैवोपजायते। एवं स्तवम् अधीयाना श्रद्धा भक्तसमन्वितः। युज्येतात्मसुखशान्ति श्रीधृति स्मृति कीर्तिभिः। न क्रोधो न मात्सर्यं न लोभो न शुभामतिः। भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे। द्यौः चन्द्रार्क नक्षत्राखं दिशो भूर्मधो दधिः। वासुदेवस्य वीर्येण विवृतानि महात्मनः। ससुरासुरगन्धर्वं शरजोक्षराक्षसं जगद्वशे वर्तेदं कृष्णस्य चराचरम्। इन्द्राणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः। वासुदेवात्मकन्याहु क्षेत्रं क्षेत्रज्ञ एव च। सर्वागमानमाचार प्रथमं परिकल्पते। आचार प्रभो धर्मो धर्मश्च प्रभुरच्युतः। ऋष्यः पितरो देवा महाभूतानि धातवः। जङ्गमं चेदा जगन्नारायणोद्भवा। योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च। वेदा शास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात्। एको विष्णो महद्भूतं पृथग्भूतानि केकशः। स्त्रीलोकान् व्याद्भूतात्मा भुङ्क्ते विश्वभुग्व्ययः। एवं स्तवन् भगवतो विष्णुव्यासेन कीर्तिताम्। पठेद्य इच्छेत् पुरुषा श्रेयः प्राप्तु सुखानि च। ईश्वरमजं देवं जगतः प्रभुमव्ययाम्। भजन्ति ये पुरुषराक्षां न ते यान्ति पराभवम्। न ते यान्ति पराभवम्। ॐ नमः।